गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम् महिम्नः पारं ते परमविदुषो यद्यसदृशी स्तुतिर्ब्रह्मादीनाम् अपि तदवसन्नास्त्वयि गिरः अथ वाच्यः सर्वः स्वमतिपरिणामा वधिगृणन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयोर् अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवतस्य तव ब्रह्मन् किं वाग् अपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामित्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यं यत्तद् जगदुदयरक्षा प्रलयकृते त्रयी वस्तुव्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानाम् अस्मिन् वरद रमणीयां रमणीं विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः किमीहः किङ्कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वय्यनवसरदुःस्थो हतधियः कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय जगतः अजन्मानो लोकः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किम् भवविदिरनारित्य भवति अनीशो वा कुर्याद् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद् ऋजुकुटिलनानापथजुषां नृणाम् एको गम्यस्त्वमसि पयसाम् अर्णव इव महोक्षः खड्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेति यत्
तव वरद तंत्रोपकरणम्। चुरास्ताम तामृद्धिम् ददति तु भवद् भ्रूप्रणिहिताम्। नहि स्वात्मा रामम् विषय मृगतृष्णा भ्रमयति। ध्रुवम् कश्चित् सर्वम् सकलमपरस्त्वद्ध्रुवमिदम्। परो द्रव्या द्रव्ये जगति गदति व्यस्त विषये। समस्ते पेतस्मिन् पुरमथन तैर्विस्मित इव। तुवन् जिह्रेमि त्वाम् न खलु ननु दृष्टा मुखरता। तवैश्वर्यं यत्नाद् यदुपरि विरञ्चिर्हरिरदः। परिच्छेत्तुं याता वनलमनलस्कन्धवपुषः। ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयते। स्वयं तस्थे ताभ्यां तव किमनुवृत्तिर्न फलति। अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरम्। दशास्यो यद्बाहून् अभृत रणकण्डूपरवशान्। शिरः पद्मश्रेणी रचित चरणां भोरुह बलेः। स्थिरायास्त्वद्भक्ते त्रिपुरहर विस्फूर्जितमिदम्। अमुष्य त्वत्सेवा समधिगत सारं भुजवनम्। बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः। अलभ्या पाताले प्यलस चलिताङ्गुष्ठ शिरसि। प्रतिष्ठा त्वय्यासीद् ध्रुवमुपचितो मुह्यति खलः। यदृद्धिं सुत्राम्णो वरद परमोच्चैरपि सतीम्। अधश्चक्रे बाणः परिजन विधेयस्त्रिभुवनः। न तच्चित्रं तस्मिन् वरिवशितरि त्वच्चरणयोर्न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः। अकाण्ड ब्रह्माण्ड क्षयचकित देवा सुरकृपा। विधेयस्यासीद्य स्त्रिनयन विषम् संहृतवतः। सकल्माषः कण्ठे तव न कुरुते न श्रियमहो। विकारोऽपि श्लाघ्यो भुवन भयभङ्ग व्यसनिनः। असिद्धार्था नैव क्वचिदपि सदेवा सुरनरे। निवर्तन्ते नित्यं जगति जैनो यस्य विशिखाः। सपश्यन्नीशत्वामितरसुरसाधारणमभूत्। स्मरः स्मर्तव्यात्मा न हि वशिशुपथ्यः परिभवः। महीपादाघाताद् व्रजति सहसा संशयपदम्। पदम् विष्णोर्भ्राम्यद् भुजपरिगरुग्णग्रहगणम्। मुहुर्द्योर्दौस्यम् याप्यनिभृतजटा ताडिततटा। जगद्द्रक्ष्यायै त्वम् नटसि ननु वामैव विभुता। वियद्व्यापी तारा गणगुणित फेनोद्गमरुचिः। प्रवाहो वाराम्यः त्रिशत लघुदृष्टः शिरसिते। जगद्दीपाकारं जलधिवलयं तेन कृतमीत्।
नैवोन्नेयम् धृतमहिम दिव्यम् तव वपुः। रथः क्षोणी यन्ता शतधृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणिः सरयिति। दिधक्षोस्ते कोऽयं त्रिपुरदृढमाडं परविधिर्विधेयै क्रीडन्त्यो न खलु परतन्त्रा प्रभुधियः। हरिस्ते साहस्रं कमलबलिमाधाय पदयोर्यदेकोने तस्मिन् निजमुदहरं नेत्रकमलम्। गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगता। क्रतौ सुप्ते जाग्रत्त्वमसि फलयोगे क्रतुमतां क्वकर्म प्रध्वस्तम् फलति पुरुषारा धनमृते। अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः। क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृताम् ऋषीणाम् आत्विज्यम् शरणद सदस्याः सुरगणाः। क्रतुभ्रंशस्त्वत्तः क्रतुफलविधान व्यसनिनो ध्रुवं कर्तुः श्रद्धा विदुरमविचाराय हि मखाः। प्रजानाथं नाथ प्रसभमविकं स्वां दुहितरं गतं रोहिदभूतां रिरमयिषुमृष्वस्य वपुषा। धनुष्पाणिर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरवशः। स्वलावण्या शंसा धृतधनुषमन्नाय तृणवते पुरः प्लुष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि। यदि स्त्रैणं देवी यमनिरतदेहार्धघटनात् अवैति त्वामद्धा बत वरदमुग्धा युवतयः। श्मशानेष्वा क्रीडा स्मरहर पिशाचा सहचरा चिता भस्मालेपः स्रगपि नृकरोटी परिकरः। अमङ्गल्यं शीलं तव भवतु नामैव मखिलं तथापि स्मर्त्रीणां वरद परमं मङ्गलमसि। मनः प्रत्यक्षित्ये सविधमविधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः। यदा लोक्याह्लादं ह्रद इव निमज्यामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनास्तत् किल भवान्। त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवहस्त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च। परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न विद्मस्तत्तत्त्वं वयं यहतु यत्त्वं न भवसि। त्रयीं तिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरान्
अकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्ण विकृति तुरीयं ते धाम ध्वनिवीरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणद गृणात्योमिति पदम्। भवः सर्वो रुद्रः पशुपतिरथोग्रः सह महास् तथा भीमेशानाविति यदभिधानाष्टकमिदम्। अमुस्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रिया यास्मै धाम्ने प्रणिहित नमस्योऽस्मि भवते। नमो नेदिष्ठाय प्रियदविष्ठाय च नमो नमः क्षोधिष्ठाय स्मरहरमहिष्ठाय च नमः। नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः। बहलरजसे विश्वोत्पत्तो भवाय नमो नमः। प्रबलतमसे तत्संहारे हराय नमो नमः। जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः। रमासि पदे निस्त्रैगुण्ये शिवाय नमो नमः। कृशपरिणतिचेतः क्लेशवश्यं क्वचेदं क्वच तव गुणसीमोल्लङ्घिनी शश्वतवृद्धिः। इति चकितममन्दीकृत्य मां भक्तिराधाद् वरद चरणयोस्ते वाक्यपुष्पोपहारम्। असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनी पत्रमूर्वी। लिखति यदि गृहीत्वा शारदा सर्वकालम् तदपि तव गुणानाम् ईश पारं न याति। असुरसुर मुनीन्द्रैरर्चितस्येन्दुमौलेर्ग्रथित गुणमहिम्नो निर्गुणस्येश्वरस्य। सकलगणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलघुवृत्तै स्तोत्रमेतच्चकार। अहर हर नवद्यं दुर्जटेः स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान् यः। स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायोः पुत्रवान् कीर्तिमाश्च। दीक्षा दानं तपस्तीर्थं ज्ञानं यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीम्। आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारि शिवमीश्वरवर्णनम्। महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम्। कुसुमदशनामा सर्वगन्धर्वराजः शिशु शशिधरमौलेर्देवदेवस्य दासः। स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् पवनमिदमकार्षेत् दिव्य दिव्यं महिम्नः। सुरवरमुनिपूज्यं
स्वर्ग मोक्षै कहेतुम् पठति यदि मनुष्यः प्राञ्जलेर् नान्यचेताः व्रजति शिव समीपम् किन्नरैः तूयमानः तवनमिदमोघम् पुष्पदन्त प्रणीतम् श्री पुष्पदन्त मुख पंकज निर्गतेन तोत्रेण किल्विषहरेण हरप्रियेण कंठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः इत्येषा वाग्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रियतां मे सदाशिवः।